दिस दिस्त्रम इज फॉर शोइंग सम रिस्पेक्ट टू लॉर्ड गणेश एंड थैंकिंग हिम फॉर गिविंग ऑल वी विश्ड फॉर आल्सो वी सरेंडर अवर सेल्व टू हिम हु एव्री एवरीथिंग एंड डव्री थी एकदंत गणेशस्त्र श्री गणेशा नम मदाँ सुत वै दृष्ट्वा विष्णुमुखा सुरा भृग्वादयच्च मुनय एक सुरा प्रणम्यतम प्रपूज्याद पुनस्त नेमुरादरा तुष्टुर्हर्ष संयुक्ता एक गणेशर देवर्षय ऊचु सदात्म सकलादिभूत ममायनौ सोहमचित बोधम अनादिमध्यानमेकमेक शरण व्रजा अनंतिद्रूपम गणेशेदेदादिवीन मध्यम हृदय प्रकाश से धरौ स्वधीस्थम विश्वादिभूत रुधियोगिनां वै प्रत्यक्षरूपेण विभान्तमेकम् सदा निरालम्ब समाधिगम्यं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितै च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्ताधरमेकदन्तौ गणेशमेकौ त्रयबोधितारं सेवन्त आपुस्तमजौ त्रिसंस्थास्तमेकदन्तौ शरणौ व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यन्तमसाविभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः या प्रेरितमेव तेन सृष्टौ सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यन्तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः तं प्रेरितं तच्च त्वया रुधिस्थौ तथा सुसृष्टौ जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयन्तमेकदन्तौ शरणं व्रजामः जाग्रत् स्वरूपौ रजसाभिभातं विलोकितं तत्कृपया यदैव तदा विभिन्नौ भवदेकरूपं तमे शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वञ च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टि त्वदा ज्ञया पालक एव विष्णुः त्वदा ज्ञया संहरको हरोऽपि तमे कदन्तं शरणं व्रजामः यदा भूर्जलमध्यसंस्था यदा प्रवहन्ति नद्यः सीमां सदा रक्षत वै समुद्रस्तमेकदन्तौ शरणं व्रजामः यदा ज्ञया दिविस्थो ददाति वै कर्मफलानि नित्यं यदा ज्ञया शैलगणोऽचलो वै तमे शरणं व्रजामः यदा ज्ञेयाशेष इलाधरो वै ज्ञेयामोहप्रदश्च कामः यदा ज्ञेयाकालधरोर्यमाच तमेकदन्तौ शरणौ रजामः यदा ज्ञया वाति विभाति वायुर्यदा ज्ञेयाग्निर्जठरादिसंस्थः यदा ज्ञेया वै सचराचरै च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदा ज्ञया सर्वमिदं विभाति अनन्तरूपैरुदिबोधकं वै तमेकदन्तं शरणं व्रजामः यञ योगिनो योगबलेन साध्यं कुर्वन्ति तङ्कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः गृत्समदौ एवं स्तुत्वा प्रह्लाद प्रह्लाददेवाः समुनयश्च वै तूष्णीम् भावम् प्रपद्यैव ननृतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा ह्येकदन्तस्तवेन वै जगादतान्महाभागान् देवर्षिन्भक्तवत्सलः एकदन्तौ उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृणुध्वंवरदोऽहं वो दास्यामि मनसिप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं ययमिच्छति तन्तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकौ सर्वल्लभते धनधान्यकम् गजश्वादिकमन्त्यन्तौ राज्यभोगल्लभे ध्रुवं भुक्तिं मुक्तिं च योग वै लभते शांतिदायकम् मारणोच्चाटनादीराज्यबंधा कंचता शुण्वता नृण भवच्च बंधहीनता एक च्लोकांशकशति पठते निच दीनाशति न तुर्लभं किंचिषुलोक वै भव असाध्यंसाधन मतस विजयी भवत्ं यठते स्त्रोत्र ब्रह्म भूत वै नर तर्शनत पूता भवन्ति वै एवं प्ररुष्टा श्रुत्वा प्रहृष्टा देवतर्षयः उचुः सर्वे भक्तियुक्ता गजाननम् इति श्री एकदन्तस्तोत्रम् सम्पूर्णम्